श्रीललिता पञ्चरत्नम् प्रातस्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुल मौक्तिकाशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वल फालदेशम् प्रातर्भजामि ललिता भुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुली पल्लवाढ्यां माणिक्यहेमवलयाङ्गद शोभमानां पुण्ड्रेक्षुचापकुसुमेषु सृणीर्दधानां प्रातर्नमामि ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायक पूजनीयं पद्माङ्कुशध्वज सुदर्शन लाञ्छनाढ्यं प्रातस्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थिति हेतुभूतां विद्येश्वरी निगमवाग्मन सातिदूरां प्रातर्वदामि ललिते तव पुण्यनामा कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोक पञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्याम् अनन्तकीर्तिम् इति श्रीमच्छङ्कराचार्य भगवतः कृतौ श्रीललिता पञ्चरत्नम्।